सत्यमुक्तं भवता। अस्तु अग्रे वर्धामहे। स्मरति भवान् यत् अद्य गीतानुवाद स्पर्धायाः निर्णय घोषणा दिवसः इति? नूनं स्मरामि प्रज्ञे। वीक्षकाः, जिस गली में तेरा घर न हो बालमा इत्येतस्य गीतस्य कृते अधिगत प्रविष्टिषु विजयी चितः अस्ति पुनरपि सपरिष्कारं उत्तरप्रदेशस्य वाराणसी वास्तव्यः आलोक कुमारः। गीतमेतत् स्वीय सुमधुर कंठेन गायति झारखंडस्य अंकितः सिन्हाः। यत्रितोते गृहं हीन स्याद्वल्लभे तत्रितो तु कदाचिन् नयायामहं यत्क्रमो हि नयाति ते द्वारं प्रति तत्क्रमेऽहं न्यस्येयं नो पदं यत्रितोते गृहं हीन स्याद्वल्लभे। जीवने मोदवैचित्र्यनेकं वरं सर्वतः सस्मितं कोरकविन्दकम् जीवने मोदवैचित्र्यनेकं वरं सर्वतः सस्मितं कोरकविन्दकम् वसन्तरम् यदुद्याने ते चरणः कण्टकक्षतः यदुद्याने ते चरणः कण्टकक्षतः तदुद्यानान्न शेष्यामि सुमं यत्स्रितो ते गृहं हीन स्याद्वल्लभे। वार्तावली पक्षतः सर्वेभ्यः भूरिशः शुभकामनाः। अधुना क्रमः अस्ति नूतन स्पर्धा गीत प्रख्यापनस्य। प्रियाः दर्शकाः, नूतन गीत स्पर्धायै अस्माभिः चितं सुस्वरान्वितम् अस्ति गीतमेतत्। अस्य गीतस्य अनुवाद प्रेषणाय अन्तिमः अवधिः अस्ति एतन्मासिकः अष्टादश दिनाङ्कः। ततः च स्पर्धा विजेत्री नामोद्घोषणं करिष्यते। अयि दर्शकाः, अन्तर्जाल फलकीयाभिः प्रतिक्रियाभिः अभिप्रेरिताः भवामो वयम्। अतः स्वीय प्रतिक्रियाः सस्नेहं प्रेषयन्तु इति अस्मदीयं निवेदनम्। सम्प्रति अनुज्ञापयन्तु अस्मान् अङ्कसमापनाय यथासमयं वार्तावल्याः नूतनाङ्कवादाय पुनरागमिष्यामः। सर्वत्र समीचीनं स्याद् इति शुभाशंसया सह नमो नमः। वचनानि रीतिरतिक्रम्यतं परिधाय समायाहि प्रेमाञ्चलम् वचनानि रीतिरतिक्रम्यतं परिधाय समायाहि प्रेमाञ्चलं यद्वयास्यामि लोकं विहाय यत्स्थले पीडयेत् मां स्मृतिर्ताति यत्स्थले पीडयेत् मां स्मृतिः तावकी क्षणमपि तत्स्थले तिष्ठेयं नहं यत्स्रितोते गृहं हीन स्याद्वल्लभे तत्स्रितो तु कदाचिन् नयायामहं यत्क्रमो हि नयाति
ते द्वारं प्रति तत्क्रमेहं न्यस्येयं नो पदं यत्त्रितोते गृहं हीनस्यात्।